श्री हनुमान अष्टोत्तर शतनाम स्तोत्रम्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदा सीता देवी मुद्रप्रदायकः अशोकवनिका चेत्र सर्वमायुविभञ्जनः सर्वबन्धविमोक्तञ्च रक्षो विध्वंसकारकः परविद्या परिहारम् परशौर्यविनाशनन परमन्त्रनिकर्ता परयन्त्रप्रभेदक सर्वग्रहविनाशी च भीमसेना सहकृत् सर्वदुःखहरं सर्वलोकचारि मनोजव पारिजातृमूलस्थ सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपञ्च सर्वयन्त्रात्मकस्थ कपीश्वरो महाकायं सर्वरोगहरप्रभं बलसिद्धिकरः सर्व विद्यसम्पत्प्रदायकम् कपिसेनानायकश्च भविष्यत्राननन कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलध्वालसन्मन्दलम्बमान शिखोज्ज्वलः गन्धर्वविद्यतत्त्वज्ञो महाबलापराक्रमः काराग्रविमोक्तञ्च शृङ्खलाबन्धमोचक सागरोत्तारकं प्रज्ञा रामदूतो प्रतापवान् वानर केसरी सुध सीता शोकनिवारक अञ्जना गर्भसम्भूतो बालाक्ष सदृशनान् विभीषण प्रियकरो दशग्रीव कुलान्तकः लक्ष्मण प्राणधातञ्च वज्रकारो महाद्युति चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षान्त काञ्चनाभ पञ्चवक्ता महातपः लङ्किणी भञ्जन श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादलशैलस्थो लङ्कापुरविधायकः सुग्रीव सचिवो धीरो शूरो दैत्यकुलान्तकः सुरार्चित महातेज रामचूडिमणिप्रदः कामरूपी पिङ्गलाक्षो वार्तिमैनाकपूजितः कबळीकृतमार्तण्डमण्डलो विजितेन्द्रियो रामसुग्रीव सन्दात्र महिरावणमर्दनः स्फुटिकाभायो वागदीशो नव्यवाक्प्रतिपण्डितः चतुर्भावो दीनबन्धो महात्मा भक्तवत्सलः सञ्जीवनगहार्थ शुचिर्वाग्मिदृढव्रत कालनेमि प्रमतनो हरिमार्कटमार्कट भान्तं शान्तं प्रसन्नात्मं शतकण्ठमधापवृतः योगी रामकथालोला सीतान्वेषपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रार्जिता भोगब्रह्मास्त्र विनिवारकः पार्थाध्वजाग्रसंवासी शरभञ्जरभेदकः दशबाहू लोकपूज्यो जाम्बवर्ति प्रीतिवर्धनः सीता समेत श्रीरामपाद सेवान्धुराधरा इत्येव श्री हनुमतो नामष्टोत्तरशतम्। या पटे शृणाया नित्यं सर्वान् कामान् वाप्नुयात्। ॐ हनुमते नमः। ॐ हनुमते नमः। ॐ हनुमते नमः।